28th दशकं गरलं तरलानलं पुरस्तात् जलधेः उद्विजगालकालकूटम् अमर स्तुतिवाद मोदनिघ्नो गिरिशहाता निपबौ भवत्प्रियार्थम् विमथत्सु सुरासुरेषु जाताः सुरभिः तां ऋषिषु निधास्त्रिधाम हयरत्नम् अभूत् अथ इभरत्नं द्युतरुः च अप्सरसः सुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलाम् अवलोक्य यां विलोलः सकलोऽपि स्पृहयां बभूव लोकः त्वयि दत्तहृदे तदैव देव्यैः त्रिदशेन्द्रो मणिपीठिकां व्यतारीत् सकलोपहृत अभिषेचनीयैः ऋषयः तां श्रुतिगीर्धिभिः अभ्यषिञ्च अभिषेक जलानुपातिमुग्धः त्वदपाङ्गैः अवभूषिताङ्गवल्ली मणिकुण्डल पीतचेलहार प्रमुखैः ताम् अमरादयो अल्वभूष वर्णाश्रजम् आत्थभृङ्गनादाः दधति सा कुचकुम्भ मल्दयाना पदशिञ्चित मञ्चुनूपुरा त्वां कलितव्रील विलासम् आससाद गिरिशद्रुहिणादि सर्वदेवाः गुणभाजो अपि अविमुक्त दोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वयि अनया अपि दिव्यमाला पुरसा तरसा ममानिथैनाः भुवनानां जननीम् अनन्यभावां त्वदुरो विलसत् तदीक्षणश्री परिवृष्टया परिपुष्टमास विश्वम् अतिमोहन विभ्रमा तदानीं मदयन्ते खलु वारुणी निरागात् तमसः पदवीम् अधास्त्वमेनाम् अतिसम्माननया महासुरेभ्यः तरुणाम्बुद सुन्दरस्तदा त्वं ननु धन्वन्तरी उत्थितो अम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हर मारुतालयेश 29th दशकम् उद्गच्छतः तव करात् अमृतं हरत्सुः दैत्येषु तान् अशरणान् अनुनीय देवा सद्यः तिरोदधित देव भवत्प्रभावात् उद्यत् स्वयूथ्यकलः दिरिचा बभूवुः श्यामामृचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरां त्वं पीयूष कुम्भकलहं परिमुच्य सर्वे तृष्णाकुलाः प्रतिययुः
त्वदुरोजकुम्भे का त्वं मृगाक्षी विभजस्व सुधाम् इमाम् इति आरूढराग विवशानभियाचतो भून् विश्वस्य ते मयि कथं कुलटास्मि दैत्याः इत्यालपन् अपि सुविश्वसितान् अतानेः मोदात् सुधा कलशमेषु ददत्सु सा त्वं दुश्चेष्टितं मम सरुध्वम् इति ब्रुवाणा पङ्क्तिप्रभेद विनिवेशित देवदैत्या लीलाविलासगतिभिः समदाः सुधां ताम् अस्मासु ह्ययं प्रणयिनी इति असुरेषु तेषु जोषं स्थितेषु अथ समाप्य सुधां सुरेषु त्वं भक्तलोकवशगे निजरूपमेत्य स्वर्भानुम् अर्धपरिपेत सुधं व्यलावीः त्वत्तः सुधा हरण्योग्यफलं परेषु दत्त्वा गदे त्वयि सुरैः खलु ते व्यगृह्ण घोरेत मूर्च्छति रणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वम् इहाविरासीः त्वं कालनेमिम् अथ मालिमुखान् जघन्तः शक्रो जघान बलिजम्भवलान् सपाका शुष्कार्द्र दुष्करवधे नमुचौचलूने फेनेन नारदगिरा न्यरुणो रणं तम् योषावपुः धनुजमोहनम् आहितं ते श्रुत्वा विलोकन कुतूहलवान् महेशः भूतैः समं गिरिजया च गतः पदं ते स्तुत्वा अब्रवीत् अभिमतं त्वमथो तिरोधाः आरामसीमनि च कन्दुकघातलीलाः लोलायमान नयनां कमनीं मनोज्ञां त्वामेष वीक्ष्य विगलत् वसनां मनोभुः वेगादनङ्ग रिपुरङ्ग समालिलिङ्ग भूयोऽपि विद्रुतवतीम् उपधाव्य देवो वीर्यप्रमोक्ष विकसत् परमार्थबोधः त्वन्मानितस्तव महत्त्वम् उवाच देव्यै तत्तादृशः त्वमव वात निकेतनाथ।